ो नारायणाय विष्णुशतनामस्तोत्रम् ओ वासुदेवं हृषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजम् वराहं पुण्डरीकाक्षं नृसिंहं नरकान्तगम् अव्यक्तं शाश्वतं विष्णुम् अनन्दमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवम् भूधरं भुवनेश्वरम् वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहगं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमम् वैकुण्डं दुष्टदमनं भूगर्भं पीदवासनं त्रिविक्रमं त्रिकालज्ञम् त्रिमूर्तिं नन्दकेश्वरम् रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दमोपेदं केशवं केशिसूदनम् वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजम् हिरण्यरेदसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम् हिरण्यतनुसङ्घाशं सूर्यायुधसमप्रभम् मेघश्यामं च दुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वदोमुघं ज्ञानं कूटस्थमजलं ज्ञानदं परमं प्रभुम् योगीशं योगनिष्णादं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शदं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथिदं पूर्वं सर्वपापप्रणाशनम् यत्पठेत् प्राधरुद्धाय स भवेद्वैष्णवो नर सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् इति विष्णुपुराणे विष्णुशतनामस्तोत्रं सम्पूर्णम् ॐ नमो नारायणाय आयेन न वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि